एवं गणपति विशेषण विशेषाय शुभपुण्यानि पुण्यतिथौ इह पृथिव्यां जम्बूद्वीपे भारतवर्षे उत्कलदेशे गंगापुरसमन्तराले भजनति उत्तरतीरे देवब्राह्मणकनिषदो फलपुरजनपदस्थितेः मध्यजमानगोत्रः नागस्य गोत्रपुण्य श्रीमदा घनश्यामदासोऽहं साधर्मणि नागस्य गोत्र्याः सेवतिरस्याः तथा सपरिवारवर्गाणां स्वात्मदशाकुटुम्बे सर्वेषां जनानां तथा ततो समस्तभक्तानां समस्तसङ्कल्पितः कर्तानां ततो समदासनार्थदातुनः मनुष्योदिष्टफलप्राप्तिपूर्वकम् इष्टदेव भगवान् श्री हनुमहावीर हनुमन्ताय प्रीतये प्रथम ब्रह्मोत्सव पूजनाङ्गदयाः घटे गणेशादि पञ्चवृता मण्डलेषु ब्रह्मसावित्री पूजन तथा जगति ददः चण्डिकामण्डलपृथिव्या प्रीते पूजनः तत्सहितः भद्रमण्डलपुरीः भगवन् श्री श्री सीतारामपूजनः तत्सहितः गणकहादिकपाल वस्तुपुरुषाणां प्रीते प्रीतिकामनाय पूजनं तत्सहितः गणपति पुरुषपूज्यादिस्तसमात्रवण पूजनम् अभ्यधिकश्राद्धः वसुधरादि संकल्पः अहं करिष्ये संकल्पितार्थे कर्मणि फलसिद्धेस्तु शीघ्रया सन्तो ओम जावन्तु वैकल्पिता पदार्थास्ते मया तथा शक्तिनोषया विद्याद्भुतः दूरमुदैति दैवं तदशतसङ्गदैवैति दूरङ्गं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्गं सुसङ्गल्पितार्थे कर्मणि फलसिद्धेस्तु शीघ्रया संतो तदनन्ते पांच पकड़ डालो